चतुर्दशकं दशकं 4 अष्टाङ्गयोगः तत्सिद्धि प्रकारश्च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनन्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथा प्रहृत् आस्महे भवदुपासनोन्मुखाः अस्फुटे वपुषीते प्रयत्नतः धारये मधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् ऊर्ध्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यजसुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्थमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्थमहरालये यदा शेषवक्त्रदहनोष्मनार्थ्यते ईयते भवदुपाश्रयस्तदाः वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महोनिलद्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्। ॐ श्री हरे नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन् नमस्ते।